ईमान् वेंकनाथ आर्यः कवितारकिककेसरी वेदान्त आचार्यभज्जोमि सनिधत्तां सदाहृके। श्रीविष्णुपुराणं नागायनम नमस्कृत्य नरं क्षैभनरोत्तमं देवीं सरस्वतीं व्यासम् ततो जयमुधीरये।

अध्यायम उन्न, मैत्रेयरिन केल्वियो, पराशररिन पदिलो, स्री सुत उभाच्छ, अराशरम उनिवरम, कृतपोर्वान्पिकत्रियम, मैत्रेय परिपप्रच, प्रणिपध्या अभिवात्यच्छ, स्वत्तोही विधाध्ययनम,

महाभागभविष्यति जन्मयम च जगद्ब्रह्म यतश्चैतत्छराचरं लीडं आसीत्यता यत्र लयमेष्यति यत्र च यक्प्रमानानि भूतानि देवादीनाश्च संभवं समुद्रपर्वतानां च

देवर्षि पार्थिवानां च चरितं यन्महामुने वेदशाखाप्रणयनं यथावत् व्यासकर्तृकम् धर्मांश्च ब्राह्मणाधीनां तथा चाश्रमवासिनां श्रोतुम् इच्छाम्यहं सर्वं त्वत्तो वासिष्ठनन्दन ब्रह्मन् प्रसाद प्रवणम् कुरुष्व मयि मानसम् येनाहम् एतज्जानीया त्वत्प्रसादान् महामुने श्रीपराशर उवाच साधु मैत्रेय धर्मज्ञ स्मारितोऽस्मि पुराधनम् पितु भगवान् वशिष्ठो यत् उवाचः रक्षसा भक्षितः पुरा क्रोधो मैत्रेया भून्म मातुलः ततोऽहं रक्षसां सत्रम् विनाशाय समारभम् भस्मीभूताश्च सदसस् तस्मिन् सत्रे निशाचराः ततः संक्षीयमानेषु तेषु रक्षस्वशेषकः माम् उवाच महाबाहो वाशिष्ठो मत्पितामहः अलम अध्यन्तकोपेन पातमन्द्युं घिमं चहि राक्षसा नापराध्यन्ति पितुस्ते विहितं हितकः भोडा नाम एव भवति क्रोधो ज्ञानावतां पुत्रः हन्यते तातकक्षेण यतस्वकृतबुक्पुमान् सांचितस्यapi महता वत्सक्लेषेण मानवे हि यशस तपसश्चैव रोधोनाशकर परह स्वर्गबवर्गव्यासेदः कारणं परमर्षयः वर्जयन्ति सदा क्रोधं तातमा तत्त्वशोभव अलम्निशाचरे दक्तेन हीनैरनपकारीभिः सत्रं ते विरमत्वेद क्षमासारा हि साधवः एवं था तेन तेनाहम् अनुनीतो महात्मना उपसंहृतवान् सत्रम् सद्यस्तत्पाक्यघौरवात् अथ प्रीतः स भगवान् वशिष्ठो मुनिसत्तमः सम्प्राप्तश्च तथा तत्र कुलस्यो ब्रह्मणः सुतः पितामहेन तत्थार्ध्य कृतासन मामुवाच माम् उवाच महाबाहो मैत्रेय पुलः अग्रजः कुलस्य उवाच वैरे महति यत्त्वाख्यात् गुरोरद्या त्वया तस्मात् समस्तानि भवान् शास्त्राणि वेत्स्यति अन्तधीर्न ममोच्छेदः क्रुद्धेनापि यतः कृतः त्वया तस्मान् महाबाध तथाम्यन्यम् महावरम् पुराणसंहिता कर्ता भवान् वत्स भविष्यति देवता पारमात्यम् च यतावत् व्यत्स्यते भवान् प्रवृत्ते च निवृत्ते च कर्मण्ये स्थमलामतिहि मतप्रसादा असन्तिक्ता तववत्सव भविष्यति तदश्च प्राह भगवान् वशिष्ठो मे पिता महः पुलस्त्येन यदुक्तं ते सर्वं ये तद्व इति पूर्वं वशिष्ठेन पुलस्येन चधिमथा यदुक्तं तत्स्मृतिमयाति अखिलं मम सोऽहं वधाम्य शेषं ते मैत्रेयः परिपृच्छते पुराणसंहितां तां निभोत यथा तथम् विष्णो सकाशात् उद्भूतं जगत्तत्रैव च स्थितं स्थितिसंयमकर्तासौ जगतो जगच्च सः पित्रा पुत्रवचो निशम्य सकलं स्मृत्वात्मनत्तत्परं सत्रं चैव निवारितं स सुमहाबाघो भवोत्तारणं धृत्वा वैष्णवम् उत्तमं मुनिवरं मैत्रेयमध्यापयात् तत्त्वार्थप्रतिपादनं प्रवदताम् सर्वार्थधं शृण्वथाणुपुराणे प्रथम अंशे प्रथमाध्यायः सम्पूर्णं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा श्रीहरिये नमः